श्रीदेशिकमङ्गलम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजम् विश्वामित्रकुलोद्भूतम् वरदार्यमहम् भजे। सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिनाम् वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम्। सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिनाम् वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम्। नभस्यमाशिश्रोणायामवतीर्णाय सूरये विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलम्। पिता यस्यानन्दसूरिः पुण्डरीकाक्षयज्वनः पौत्रो यस्तनयस्तोतारम्भायास्तस्य मङ्गलम्। वेङ्कटेशावतारोऽयम् तद्घण्टाम् श्रोतवा भवेत् यतीन्द्राम् श्रोतवेद्येवम् वितर्क्यायास्तु मङ्गलम्। श्रीभाष्यकारः पन्थानमात्मना दर्शितम् पुनः उद्धर्तुमागतो नूनमित्युस्तायास्तु मङ्गलम्। यो बाल्ये वरदार्यस्य प्राचार्यस्य पराम् दयाम् अवाप्य वृद्धिम् गमितस्तस्मै योग्याय मङ्गलम्। रामानुजार्यादात्रेयान्मातुलाः सकलाः कलाः अवापविंशत्यब्देयस्तस्मै प्राज्ञाय मङ्गलम्। श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम्। सांस्कृतेभिर्द्राविडीभिर्बह्वीभिर्कृतिभिर्जनान् यः समुज्जीवयामास तस्मै सेव्याय मङ्गलम्। यख्यातिलाभभूयासु विमुखो वैष्णवे जने क्रयणीयदशाम् प्राप्तस्तस्मै भव्याय मङ्गलम्। यस्मादेव मया सर्वम् शास्त्रमग्राहिनान्यतः तस्मै वेङ्कटनाथाय मम नाथाय मङ्गलम्। पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम्। पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम्। यः कृतम् वरदार्येण वेदान्ताचार्यमङ्गलम् आशास्तेऽनुदिनम् सोऽपि भवेन्मङ्गलभाजनम्। यः कृतम् वरदार्येण वेदान्ताचार्यमङ्गलम् आशास्तेऽनुदिनम् सोऽपि भवेन्मङ्गलभाजनम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।